ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గుర్భ్యోనమ శ్రీమాత్రే నమ శ్రీ దత్తాష్టకం బ్రహ్మ విష్ణు మహేశ్వర్ల వంశస్వరూపమే దత్తాత్రేయుడని మనందరికీ తెలుసు ఈ స్వామిని భక్తి శ్రద్ధలతో సేవించి చాలామంది తరిస్తున్నారు శ్రీ శంకరాచార్య విరచితమైన ఈ దత్తాష్టకాన్ని పఠించిన లేదా విన్న జ్ఞానప్రాప్తి కలుగుతుంది కోరికలు తీరుతాయి కైవల్య మోక్షాకరుడు కూడా ఈ స్వామి అని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ దత్తాష్టకం అదౌ బ్రహ్మ మునీశ్వరం హరిహరం సత్వం రజస్తామసం ब्रह्माण्डं च त्रिलोकपावनकरं त्रैमूर्तिरक्षाकरं भक्तानामभयातरूपसंहितं सोऽहं स्वयं भावयन् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरं विश्वं विष्णुमयं स्वयं शिवमयं ब्रह्मा मुनीन्द्रामयं ब्रह्मेन्द्रादिसुरोगणार्चितमयम् सत्यं समुद्रामयं सप्तं लोकमयं स्वयं जनमयं मध्यादिवृक्षामयं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् आदित्यादिग्रहास्वधा ऋषिगणं वेदोक्तमार्गे स्वयं वेदं शास्त्रपुराणपुण्यकथितं ज्योतिस्वरूपं शिवम् एवं शास्त्रस्वरूपया त्रयगुणैस्त्रैलोक्यरक्षाकरं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् उत्पत्तिस्थितिनाशकारणकरं कैवल्यमोक्षाकरं कैलासादिनिवासिनं शशिधरं रुद्राक्षमालागं हस्ते चापदनुशरांश्च मुसलम् खट्वाङ्गचर्माधरं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरं शुद्धं चित्तमयं सुवर्णमयदं बुद्धिं प्रकाशामयं भोग्यं भोगमयं निराहतमयं मुक्तिप्रसन्नामयं दत्तं दत्तमयं दिगम्बरमयं ब्रह्माण्डसाक्षात्करं सोऽहं दत्तदिगम्बरं दिगम्बरं वसतु मे चित्तमहत्सुन्दरं सोऽहं रूपमयं परात्परमयं निस्सङ्गनिर्लिप्तकं नित्यं शुद्धनिरञ्जनं निजगुरुं नित्योत्सवं मङ्गलं सत्यं ज्ञानमनन्तब्रह्महृदयं व्याप्तं परोदैवतं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरं काषायं करदण्डधारपुरुषम् रुद्राक्षमालागं भस्मोद्दूलितलोचनं कमलजं कोल्हापुरीभिक्षणं काशीस्नानजपादिकं यतिगुरुं तन्माहुरीवासितं सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरं कृष्णातीरनिवासिनं निजपदं भक्तार्थसिद्धिप्रदम् मुक्तिं दत्तदिगम्बरं यति गुरुं नास्तीति लोकाञ्जनं सत्यं सत्यमसत्यलोकमहिमा प्राप्तव्यभाग्योदयम् सोऽहं दत्तदिगम्बरं वसतु मे चित्ते महत्सुन्दरम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीदत्ताष्टकं सर्वं श्रीकृष्णार्पणमस्तु